श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। दशश्लोकी ग्रन्थस्य प्रथमं श्लोकमादौ पठामः। न भूमिर्न तोयन्न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। जीवेश्वरादिव्यवस्थानिरूपणार्थं वेदान्तशास्त्रे नैकाः प्रक्रियाः प्रतिपाद्यन्ते। ताः प्रक्रियाः इदानीं निरूप्यन्ते। तत्रादौ आभासवादः आभासवादी अपि पक्षद्वयं वर्तते। तत्र प्रथमः पक्षः अस्माभिः पूर्वस्मिन् पाठे दृष्टः। प्रथमः पक्षः वार्तिककाराणां पक्षः। अस्मिन् पक्षे तत्त्वमर्थयोः तत्त्वं पदयोः वाच्यार्थयोः साक्षिचैतन्यम् अन्तर्भूतं नास्ति। तस्मात् महावाक्ये तत्त्वं पदयोः जहल्लक्षणा आश्रीयते इति अयं जहल्लक्षणा पक्षः। एतदस्माभिः पूर्वं विचारितम्। इदानीं तस्मिन्नेव अपरः पक्षः उच्यते। अयं पक्षः कुतः प्रतिपाद्यते इति चेत् अयं द्वितीयः पक्षः कुतः प्रतिपाद्यते इति चेत् प्रथमे पक्षे केषाञ्चिदरुचिः स्यात्। प्रथमतः तत्र जहल्लक्षणा पक्षः आश्रितः। जहल्लक्षणा भाष्यकारादीनां सम्मता नास्ति।
भाष्यकारादीनाम् अन्येषाम् आचार्याणां सम्मता लक्षणा तु जहदजहल्लक्षणा न तु जहल्लक्षणा इति एका अरुचिः। अपरा अरुचिः तस्मिन् पक्षे बन्धमोक्षयोः वैयधिकरण्यम् इति दोषः आशङ्कितः। अयं दोषः प्रायः समाहितश्च, तथापि तत् सम्यक् न समाहितम्। बन्धमोक्षवैयधिकरण्यम् इति एकः दोषः। अपरोऽपि दोषः उक्तः आसीत्। सः कः? पूर्वमस्माभिर्दृष्टम्। एकः दोषः बन्धमोक्षयोः वैयधिकरण्यः, अपरः स्वनाशार्थं प्रवृत्त्यनुपपत्तिः इत्यपरोऽपि दोषः उक्तः आसीत्। अयमपि दोषः प्रायः समाहितः, किन्तु तत्समाधानं बहुभ्यः न रोचेत इत्यतः अस्मिन्नेव आभासवादे अपरः पक्षः उच्यते। तद्वयं पठामः। अथवा आभासाविविक्तचैतन्यम् अपि तत्त्वमसि पदवाच्यम्। अथवा इति अपरः पक्षः आरभ्यते। अयमपि आभासवादे एव। अस्मिन् पक्षे साक्षिचैतन्यं जीवेश्वरपदार्थयोः अन्तर्भूतं वर्तते। पूर्वस्मिन् पक्षे किं दृष्टम् इति चेत्, जीवः इत्युक्ते तत्र साक्षिचैतन्यम् अन्तर्भूतं नासीत्। केवलः अंतःकरणे प्रतिबिंबितं यत् चैतन्यं वर्तते, चिदाभासः, सः एव जीवपदवाच्यः आसीत्। तत्र साक्षिचैतन्यं जीवे अन्तर्भूतं नासीत्। तस्मात् त्वंपदस्य वाच्यार्थे साक्षिचैतन्यस्य अन्तर्भावः नासीत्। एवमेव अज्ञाने यः चिदाभासो वर्तते, अज्ञाने वर्तमानः चिदाभासः, अविद्यायां वर्तमानः चिदाभासः ईश्वरपदवाच्यः आसीत्, नाम तत्पदवाच्यार्थः आसीत्। तत्रापि साक्षिचैतन्यम् अन्तर्भूतं नास्तीति कृत्वा तत्पदे अपि जहल्लक्षणा आश्रिता आसीत् इति पूर्वः पक्षः। किन्तु अत्र अस्मिन् पक्षे तत्त्वमर्थयोः वाच्यार्थे साक्षिचैतन्यस्य अपि अन्तर्भावः स्वीक्रियते। तत् कथम् इत्युक्ते आभास अविविक्तचैतन्यम् अपि। यत् साक्षिचैतन्यं चिदाभासेन सह अविविक्तं वर्तते, तत् साक्षिचैतन्यम् अपि तत्त्वमसि पदवाच्यम्
नाम तत्त्वं पदवाच्यम् इत्यर्थः। तत्पदे तत्पदस्य त्वंपदस्य च वाच्यार्थयोः अन्तर्भूतं भवति। अयमेव पक्षः विद्यारण्यस्वामिभिरप्याश्रितः। तत्र पञ्चदश्यां जीवः इत्युक्ते कः इति चेत् चैतन्यं यदधिष्ठानं लिङ्गदेहश्च यः पुनः चिच्छाया लिङ्गदेहस्था तत्सङ्घो जीव उच्यते इति। अधिष्ठानचैतन्यं तेन सह अविविक्तः चिदाभासः अपि च उपाधिः अंतःकरणम् एतत्त्रयं मिलित्वा जीवपदवाच्यं भवति इति। इयं प्रक्रिया तत्राप्याश्रिता वर्तते। तेन वाच्यैकदेशस्य अत्यागात् अस्मिन् पक्षे जहदजहल्लक्षणा एव इति न कोऽपि दोषः। तेन अत्र किं सिद्धं भवति इति चेत् अस्मिन् पक्षे महावाक्यविचारावसरे जहदजहल्लक्षणा आश्रयणीया भवति, न तु जहल्लक्षणा। कुतः इति चेत् अत्र चैतन्यम् अपि साक्षिचैतन्यम् अपि वाच्यार्थे अन्तर्भूतं वर्तते। वाच्यार्थस्य एकदेशो भवति इत्यतः जहदजहल्लक्षणा आश्रिता भवति। तेन तेन नाम चैतन्यस्यापि, तेन इत्युक्ते चैतन्यस्यापि वाच्यार्थे अन्तर्भूतत्वेन हेतुना वाच्यैकदेशस्य अत्यागात् यदा तत्त्वमर्थयोः लक्ष्यार्थं स्वीकुर्मः तदा वाच्यार्थस्य पूर्णतया त्यागः न करणीयो भवति। पूर्वस्मिन् पक्षे वाच्यार्थः पूर्णतया त्यक्तो भवति, किन्तु अत्र तथा नास्ति। वाच्यार्थस्य एकदेशस्यैव त्यागः अत्र करणीयो भवति। कः अंशः वाच्यार्थस्य कः अंशः त्यक्तव्यो भवति इत्युक्ते तत्र उपाध्यंशः चिदाभासांशश्च त्यक्तव्यो भवति, किन्तु तत्र वर्तमानः यः चैतन्यांशः सः गृहीतो भवति, अपरित्यक्तो भवति इत्यतः अत्र जहदजहल्लक्षणा नाम भागत्यागलक्षणा आश्रिता भवति। वाच्यैकदेशस्य अत्यागात्, वाच्यैकदेशभूतस्य चैतन्यस्य अत्यागात् अस्मिन् पक्षे नाम द्वितीय पक्षे, आभासवादे द्वितीय पक्षे जहदजहल्लक्षणा एव, जहदजहल्लक्षणा एव आश्रिता भवति। अत्र जहल्लक्षणायाः अवसरो नास्ति इत्यतः अयं पक्षः अन्येषाम् आचार्याणां मतेन सह विरुद्धा न भवति। जहदजहल्लक्षणा एव इति न कोऽपि दोषः। अत्र पूर्वोक्तः पूर्वस्मिन् पक्षे जहल्लक्षणाश्रयणे यः दोषः आसीत् सः दोषः अत्र परिहृतो भवति। अपि च बन्धमोक्षयोः वैयधिकरण्यादयो दोषाः अपि
अस्मिन् पक्षे समाहिताः भवन्ति। अयमेव पक्षः आभासवादः इति गीयते। अयमेव पक्षः नाम एतावदुक्तः एव पक्षः आभासवादः इति गीयते। गीयते नाम कथ्यते इत्यर्थः। अयं पक्षः आभासवादः। अत्र आभासवादः प्रतिबिम्बवादः इति पक्षद्वयम् अस्ति। इतः अग्रे प्रतिबिम्बवादः प्रतिपाद्यते। एतावत्पर्यन्तम् आभासवादः, अग्रे प्रतिबिम्बवादः प्रतिपाद्यते। अत्र आभासवादस्य प्रतिबिम्बवादस्य च कः भेदः इति चेत्, आभासवादे यः चिदाभासः वर्तते नाम चैतन्यस्य उपाधौ यः प्रतिबिम्बः सः एव चिदाभासः इत्युच्यते। किन्तु आभासवादे अयं चिदाभासः बिम्बचैतन्यात् भिन्नः अपि च मिथ्या इति अङ्गीक्रियते। किन्तु प्रतिबिम्बवादे इतो वैलक्षण्येन यः प्रतिबिम्बः अस्ति सः बिम्बाद् वस्तुगत्या भिन्नः इति नोच्यते। प्रतिबिम्बः बिम्बाद् अभिन्नः, किन्तु तस्य प्रतिबिम्बितत्वं मिथ्याभासते। प्रतिबिम्बे यत् प्रतिबिम्बितत्वं वर्तते तत्तु अध्यस्तम्, किन्तु प्रतिबिम्बः स्वयं अध्यस्तो न भवति। प्रतिबिम्बः वस्तुगत्या बिम्बः एव। अयं प्रतिबिम्बवादः। नाम आभासवादे प्रतिबिम्बः बिम्बाद् भिन्नः, किन्तु प्रतिबिम्बवादे प्रतिबिम्बः वस्तुगत्या बिम्बः एव। बिम्बप्रतिबिम्बयोः अभेदः प्रतिबिम्बवादे स्वीक्रियते। अयमेव अनयोः पक्षयोर्मध्ये भेदः। इदानीं प्रतिबिम्बवादं पश्यामः। अज्ञानोपहितं बिम्बचैतन्यम् ईश्वरः अन्तःकरणतत् संस्कारावच्छिन्नाज्ञानप्रतिबिम्बितं चैतन्यं जीवः इति विवरणकाराः। अत्र प्रतिबिम्बवादे अपि अनेके पक्षाः वर्तन्ते। तत्र विवरणकाराणां पक्षः पञ्चपादिकायाः विवरणम् इति किञ्चित् व्याख्यानं वर्तते। तेषां विवरणकाराणां पक्षः इदानीमुच्यते। अस्मिन् पक्षे ईश्वरः कः, जीवः कः इति चेत्, बिम्बचैतन्यम् ईश्वरः, अज्ञाने प्रतिबिम्बितं चैतन्यं जीवो भवति इत्ययं पक्षः। अत्र
बिम्बचैतन्यम् इत्युक्ते यदा यथा वयं मुखस्य दृष्टान्तं स्वीकृत्य चिन्तयामः। मम मुखं वर्तते, यदा मम मुखं केवलं तिष्ठति तदा तन्मुखं बिम्बम् इत्यपि वक्तुं न शक्यते, प्रतिबिम्बम् इत्यपि वक्तुं न शक्यते। केवलं मुखं तिष्ठति इति चेत् तद् बिम्बम् अपि न भवति, प्रतिबिम्बम् अपि न भवति, तत्तु मुखम्। किन्तु यदा मम मुखस्य पुरतः दर्पणः तिष्ठति, कश्चन दर्पणस्तिष्ठति, तदा किं भवति इति चेत् मम मुखं बिम्बम् इत्युच्यते। यदा मम मुखस्य पुरतः दर्पणं तिष्ठति तदा मम मुखं बिम्बम् इत्युच्यते। अपि च तत्र दर्पणे दृश्यमानं यद् मुखं वर्तते तत् प्रतिबिम्बम् इत्युच्यते। यदा दर्पणं नास्ति तदा मम मुखस्य बिम्बम् इत्यपि नाम नास्ति, तत्तु बिम्बम् अपि न भवति, तत्तु शुद्धं मुखम्। एवमेव यदि अज्ञानमेव नास्ति, यदा अज्ञानमपि नास्ति तदा यत् चैतन्यं वर्तते तत् शुद्धचैतन्यम् इत्युच्यते, शुद्धं चैतन्यम्। किन्तु यदा तस्य चैतन्यस्य पुरतः अज्ञानं तिष्ठति तदा तच्चैतन्यं बिम्बचैतन्यम् इत्युच्यते। तादृशं बिम्बचैतन्यम् अस्यां प्रक्रियायाम् ईश्वरः इति कथ्यते। तदेवात्रोक्तम् अज्ञानोपहितं बिम्बचैतन्यम् ईश्वरः। अज्ञानोपहितं नाम तस्य अज्ञानम् उपाधित्वेन वर्तते, नाम तस्य पुरतः अज्ञानं वर्तते, तत्सम्बद्धम् अज्ञानम् अस्ति, तदा तच्चैतन्यम् ईश्वरः इत्युच्यते। ततः परं किं भवति? अज्ञाने अज्ञाने अंतःकरणस्य संस्कारः अस्ति। यदा सुषुप्त्यवस्था वा प्रलयावस्था वा भवति तदा अस्माकम् अंतःकरणं कुत्र तिष्ठति? तदज्ञाने तिष्ठति। संस्काररूपेण अस्माकम् अंतःकरणम् अज्ञाने तिष्ठति। कदा? सुषुप्त्यवस्थायां वा प्रलयावस्थायां वा। तस्मात् तादृशम् अज्ञानं नाम सुषुप्त्यवस्थायां वा प्रलयावस्थायां वा यदज्ञानं भवति तदज्ञानम् अंतःकरणसंस्कारविशिष्टम् अज्ञानम् इत्युच्यते। नाम तत्र अंतःकरणं संस्काररूपेण वर्तते इत्यतः सुषुप्त्यवस्थागतं वा प्रलयावस्थागतं वा अज्ञानम् अंतःकरणसंस्कारविशिष्टम् इत्युच्यते। किन्तु जाग्रदवस्थायां वा स्वप्नावस्थायां वा तदन्तःकरणम् अभिव्यक्तं भवति, तदा अज्ञानम् अंतःकरणविशिष्टम् इत्युच्यते। यदा अंतःकरणम् अभिव्यक्तं वर्तते तदा
अंतःकरणं न तदा अज्ञानम् अंतःकरण विशिष्टम् इत्युच्यते। नाम तद् अंतःकरणम् अज्ञानस्य कार्यम्। यथा घटः मृदः कार्यं, यदा मृदि घटो वर्तते, घटः अभिव्यक्तो वर्तते, तदा तस्मिन् घटे वर्तमाना मृत् घटावच्छिन्नं मृत् इति, घटावच्छिन्ना मृत् इति वक्तुं शक्यते खलु। तथैव यदा अंतःकरणम् अभिव्यक्तं तिष्ठति तदा तस्मिन् अंतःकरणे कारणरूपेण वर्तमानं यद् अज्ञानमस्ति तत् अंतःकरणावच्छिन्नम् अज्ञानम् इत्युच्यते। अवगतं खलु। तदेव अंतःकरण तत्संस्कारावच्छिन्न अज्ञानम्। नाम अत्र अंतःकरणावच्छिन्नम् अज्ञानम् कदा वर्तते इति चेत् जागृदवस्थायां स्वप्नावस्थायां वा अंतःकरणावच्छिन्नम् अज्ञानं तिष्ठति। किन्तु सुषुप्तौ अथवा प्रलये अंतःकरण संस्कारावच्छिन्नम् अज्ञानं भवति। अनयोः उभयोः अपि अज्ञानयोः, नाम अज्ञानस्य अवस्थाद्वयं वर्तते। अस्मिन् अज्ञाने यत् चैतन्यं प्रतिबिम्बितं भवति तत् चैतन्यं जीवः इति कथ्यते। अत्र बिम्बचैतन्यम् ईश्वरः, अज्ञाने प्रतिबिम्बितं चैतन्यं जीवः इति जीवेश्वरयोः भेदः। अस्मिन् पक्षे यः प्रतिबिम्बः वर्तते, नाम जीवः, जीवस्तु प्रतिबिम्बः, सः वस्तुगत्या बिम्बात् भिन्नो नास्ति। बिम्बः एव प्रतिबिम्बः, किन्तु तस्य यत् प्रतिबिम्बितत्वं वर्तते, यथा दृष्टान्ते प्रदर्शयामि। मम मुखं तु बिम्बं, यदा दर्पणं पुरतस्तिष्ठति तदा मम मुखं बिम्बम् इत्युच्यते। तस्य प्रतिबिम्बः दर्पणे, दर्पणस्य अन्तस्तिष्ठति, अन्तः इव दृश्यते। दर्पणान्तर्गतत्वेन दृश्यते। दर्पणान्तर्गतत्वेन दृश्यमानं मुखं प्रतिबिम्बम् इत्युच्यते। किन्तु वस्तुगत्या तत्र दृश्यमानं मुखं मम मुखमेव, तत्र अन्यत् मुखं नास्ति, तत्तु मम मुखमेव। किन्तु तत्र केचन धर्माः भासन्ते। यदा मम मुखस्य प्रतिबिम्बं भवति तस्मिन् प्रतिबिम्बे केचन धर्माः भासन्ते। यथा यदि दर्पणं मलिनं वर्तते तर्हि मुखम् अपि मलिनं भासेत। तत्र दृश्यमानाः या प्रतिबिम्बगताः धर्माः ते तु अध्यस्ताः सन्ति, ते तु मुखे आरोपिताः सन्ति। यदा ते धर्माः निषिध्यन्ते तदा तन्मुखं तु बिम्बेन सह एकमेव भवति, बिम्बेन बिम्बादभिन्नमेव तिष्ठति इति इयं प्रक्रिया। तथैव अज्ञाने प्रतिबिम्बितं यत् चैतन्यं वर्तते तत्र दृश्यमानाः ये धर्माः, संसारित्वादयो धर्माः, ते सर्वेपि अध्यस्ताः सन्ति।
किन्तु वस्तुगत्या तत् प्रतिबिम्बं बिम्बचैतन्यम् एव इति जीवेश्वरयोः ऐक्यम् अस्मिन् पक्षे प्रतिपाद्यते। अयम् एकः प्रतिबिम्बवादः, नाम प्रतिबिम्बवादे एकः पक्षः। अयं पक्षः विवरणकाराणां पक्षः। इतः परं प्रतिबिम्बवादे एव अन्यः कश्चन पक्षोऽपि वर्तते, सः संक्षेपशारीरककाराणां पक्षः। सर्वज्ञात्ममुनिभिः संक्षेपशारीरकम् इति कश्चन ग्रन्थो विरचितः। तैः अपि प्रतिबिम्बवाद एव अभ्युपेयते, किन्तु तत्र ईषद्भेदः अस्ति। तदिदानीं पश्यामः। अज्ञानप्रतिबिम्बितं चैतन्यम् ईश्वरः, बुद्धिप्रतिबिम्बितं चैतन्यं जीवः, अज्ञानोपहितं बिम्बचैतन्यं शुद्धम् इति संक्षेपशारीरककाराः। सर्वज्ञात्ममुनीनां पक्षः कुतः इदानीम् उपस्थाप्यते इति चेत्, पूर्वस्मिन् पक्षे केषाञ्चित् अरुचिः स्यात्। तत् कुतः? किञ्चित् श्रुतिवाक्यं वर्तते, कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति। कार्योपाधिः जीवः, कारणोपाधिः ईश्वरः इति। किन्तु विवरणकाराणां मतं एतत् श्रुतिवाक्येन विरुद्धं भासते। कुतः? तत्र कारणोपाधिः अपि जीवः इत्येवोच्यते। अज्ञानसंस्कारविशिष्टं चैतन्यम्, अज्ञानसंस्कारे प्रतिबिम्बितं चैतन्यं, नाम अन्तःकरणसंस्कारावच्छिन्नाज्ञानप्रतिबिम्बितं चैतन्यं यदि जीवः इत्युच्यते, तर्हि जीवः कारणोपाधिरपि भवति इति अयं पक्षः, विवरणकाराणां पक्षः। तत्र ईषद् श्रुतिविरोधः भासते इति केषाञ्चित् आक्षेपः स्यात्। वस्तुगत्या तस्य समाधानं किञ्चित् वक्तुं शक्यते, किन्तु केषाञ्चित् तत्र अरुचिः स्यात्। तस्मात् संक्षेपशारीरककारैः कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति श्रुतिवाक्यम् आश्रित्य अन्या प्रक्रिया प्रदर्शिता वर्तते। तत् कथम् इति चेत्, अज्ञानप्रतिबिम्बितं चैतन्यम् ईश्वरः। अत्र ईश्वरः अपि प्रतिबिम्बः एव। पूर्वस्मिन् पक्षे ईश्वरः प्रतिबिम्बः न, ईश्वरः बिम्बः एव। अत्र अज्ञानप्रतिबिम्बितं चैतन्यम् ईश्वरः। तर्हि जीवः कः? बुद्धिप्रतिबिम्बितं चैतन्यं जीवः। बुद्धिप्रतिबिम्बितं नाम अन्तःकरणे प्रतिबिम्बितं चैतन्यं जीवः इति
कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इतीदं श्रुतिवाक्यम् अविरुद्धं भवति। अज्ञानोपहितं बिम्बचैतन्यं शुद्धम्। एतेषां मते अज्ञानोपहितं चैतन्यं शुद्धं चैतन्यम् इत्युच्यते। पूर्वस्मिन् पक्षे तु अज्ञानोपहितं चैतन्यम् ईश्वरः इत्यासीत्। अत्र अज्ञानोपहितं चैतन्यम् ईश्वरः न भवति, किन्तु तत् शुद्धचैतन्यमेव भवति। अज्ञानोपहितं चैतन्यं नाम अज्ञानोपलक्षितम् इत्यर्थः। यच्चैतन्यम् अज्ञानस्य आश्रयत्वेन ज्ञायते तादृशं चैतन्यं शुद्धं चैतन्यं नाम जीवेशयोः अनुस्यूत साक्षिरूपं चैतन्यम् इत्यर्थः। जीवेश्वरोभयोरपि उभयोरप्यनुस्यूतं नाम जीवस्यापि ईश्वरस्यापि अधिष्ठानभूतं यत् साक्षिचैतन्यं तदेव शुद्धचैतन्यम् इत्युच्यते। इति संक्षेपशारीरककाराः। एवं संक्षेपशारीरककाराणां मतम्। अनयोः पक्षयोः बुद्धिभेदात् जीवनानात्वम्। अनयोः पक्षयोः जीवानां नानात्वं कथं प्रतिपाद्यते इति चेत् यतो बुद्धेः भेदः वर्तते, बुद्धयः अनेकाः वर्तन्ते, अंतःकरणानि अनेकानि वर्तन्ते, तस्मात् अंतःकरणे प्रतिबिम्बितानि चैतन्यानि अपि अनेकानि सन्ति इत्यतः जीवनानात्वम् उपपद्यते। प्रतिबिम्बस्य पारमार्थिकत्वात् जहदजहल्लक्षणा एव तत्त्वमादिपदेषु। अस्मिन् पक्षे प्रतिबिम्बः पारमार्थिकः एव भवति। आभासवादे प्रतिबिम्बस्य पारमार्थिकत्वं नास्ति। आभासवादे तु प्रतिबिम्बः मिथ्या, किन्तु अस्मिन् पक्षे प्रतिबिम्बः पारमार्थिकः। प्रतिबिम्बः बिम्बात् वस्तुगत्या विलक्षणः न भवति। बिम्बः एव प्रतिबिम्बरूपेण भासते। तस्य प्रतिबिम्बत्वम् इति यः धर्मो वर्तते सः मिथ्या। तदेव व्याख्याने उच्यते प्रतिबिम्बत्वरूपधर्मविशिष्टतया मिथ्यात्वे अपि। यद्यपि प्रतिबिम्बः प्रतिबिम्बत्वरूपधर्मविशिष्टतया मिथ्या, किन्तु वस्तुगत्या प्रतिबिम्बः सत्यः एव, पारमार्थिकः एव। इत्युक्ते प्रतिबिम्बस्य यत् प्रतिबिम्बितत्वं वर्तते तन्मिथ्या। यथा दर्पणे दृश्यमानं मुखं तस्य दर्पणान्तर्गतत्वं मिथ्या। वस्तुगत्या तु दर्पणस्य अन्तः मुखं नास्ति। मुखं तु अत्रैव तिष्ठति, मम ग्रीवायामेव तिष्ठति। तस्मात् दर्पणे यद् मुखं दृश्यते तस्य दर्पणान्तर्गतत्वं मिथ्या, किन्तु मुखं मिथ्या नास्ति, मुखं तु सत्यमेव। तथैव यत् प्रतिबिम्बं
जीवचैतन्य रूपम ईश्वर चैतन्य रूपम च प्रतिबिंबम यद्वर्तते तस्य प्रतिबिंबितत्वं मिथ्या, किंतु प्रतिबिंबः एव मिथ्या न। प्रतिबिंबस्य यत् स्वरूपं तत्तु सत्यमेव इति प्रतिबिंबवादिनः वदन्ति। तस्मात् प्रतिबिंबस्य पारमार्थिकत्वात् अस्मिन् पक्षे प्रतिबिंबः पारमार्थिकः। तस्मात् जहदजहल्लक्षणा एव तत्त्वमादिपदेषु तत्त्वमादिपदेषु जहदजहल्लक्षणा एव आश्रयणीया भवति। तत्कथम् इत्युक्ते त्वं पदस्य वाच्यार्थः कः? प्रतिबिंबत्वधर्मविशिष्टः। प्रतिबिंबत्वधर्मविशिष्टं चैतन्यं त्वं पदस्य वाच्यार्थो भवति। किंतु यदि तस्मिन् वाच्यार्थे यदि प्रतिबिंबत्वधर्मः त्यज्यते तदा किम् अवशिष्यते? प्रतिबिंबस्य स्वरूपम् अवशिष्यते। एवं तत्र भागत्यागलक्षणा एव प्रवर्तते। प्रतिबिंबत्वाद्यंश परित्यागेन वाच्यार्थैकदेशरूप शुद्ध चिद्बोधोपायिका वृत्तिः भागाख्या एव। तत्र प्रतिबिंबत्वाद्यंश परित्यागेन प्रतिबिंबत्वाद्यंश प्रतिबिंबत्वं परित्यज्यते तदा किम् अवशिष्यते? स्वरूपम्। प्रतिबिंबस्य स्वरूपं तद् लक्ष्यार्थतया स्वीक्रियते इति भागत्यागलक्षणा स्वीकृता भवति इति अस्मिन्नपि पक्षे विरोधो नास्ति। इममेव च प्रतिबिंबवादम् आचक्षते। इममेव वादं प्रतिबिंबस्य सत्यत्वम् अस्मिन् वादे स्वीक्रियते। अयं वादः प्रतिबिंबवादः इत्युच्यते। अग्रे तृतीयः वादः आभासवादस्तु प्रथममेव दृष्टः। प्रथमः आभासवादः, ततः परं प्रतिबिंबवादः। अग्रे अवच्छेदवादः इति कश्चन वादः अस्माभिर्दृश्यते। अवच्छेदवादः इति वाचस्पतिमिश्राणां मतम्। वाचस्पतिमिश्रैः भामती इति ब्रह्मसूत्रभाष्यस्य व्याख्यानं लिखितं। तेषां मतम् इदानीं प्रतिपाद्यते। अज्ञानविषयीकृतं चैतन्यम् ईश्वरः, अज्ञानाश्रयीभूतं च जीवः इति वाचस्पतिमिश्राः। पूर्वयोः पक्षयोः नाम पूर्वं ये पक्षाः अस्माभिर्दृष्टाः तेषु पक्षेषु अज्ञानस्य आश्रयः जीवः इति न स्वीकृतः आसीत्। अज्ञानस्य आश्रयः शुद्धचैतन्यं ब्रह्म इत्येव
पूर्वयोः पक्षयोः स्वीकृतः आसीत्। किन्तु वाचस्पतिमिश्राणां तत्र अरुचिर्दृश्यते। वाचस्पतिमिश्राः अज्ञानं ब्रह्माश्रितं न मन्वते, किन्तु अज्ञानं जीवाश्रितम् इति तेषां मतम्। एवम् अज्ञानस्य आश्रयभूतं यच्चैतन्यं वर्तते तच्चैतन्यं जीवः इत्युच्यते। अज्ञानस्य विषयभूतं यच्चैतन्यं तच्चैतन्यम् ईश्वरः इति। वयं ज्ञानस्य आश्रयः विषयः इति सर्वस्यापि ज्ञानस्य आश्रयः विषयः इति वक्तव्यं भवति। यदा कस्यचित् ज्ञानस्य चर्चा क्रियते तदा तस्य ज्ञानस्य आश्रयः कः, विषयः कः इति वक्तव्यं भवति। यदि ज्ञानम् अस्ति इति वदामि तदा भवद्भिः किं पृच्छ्यते? कस्य ज्ञानम्, कस्य विषयस्य ज्ञानम्? कस्य विषयस्य ज्ञानम् इति पृच्छ्यते चेत् मया किमुच्यते? घटस्य ज्ञानम्, घटज्ञानम्। घटज्ञानम् इत्युक्ते घटविषयकं ज्ञानम् इत्यर्थः। नाम घटः ज्ञानस्य विषयो भवति। केवलं घटज्ञानम् इत्युक्ते न पर्याप्तम्, इतोपि आकांक्षा भवति। अस्य ज्ञानस्य आश्रयः कः, कस्य घटज्ञानं भवति इति अज्ञानस्य आश्रयः वक्तव्यं भवति। मम घटज्ञानम् अस्ति, अहं घटं जानामि। यदा अहं घटं जानामि इति मया उच्यते तदा अस्य ज्ञानस्य आश्रयः कः? आश्रयः अहम्। कुतः? मम घटज्ञानं जातम् इति। ज्ञानस्य विषयः कः? घटः इति ज्ञानस्य आश्रयः विषयः अपि वक्तव्यं भवति। यथा ज्ञानस्य आश्रयः विषयश्च भवतः तथैव अज्ञानस्यापि आश्रयः विषयश्च भवतः। यदि मम घटाज्ञानं वर्तते, अहं घटं न जानामि, अहं घटं न जानामि इति यदा वदामि तदा मम घटस्य अज्ञानं वर्तते इति तस्य अर्थः। अहं घटं न जानामि इत्युक्ते मम घटस्य अज्ञानं वर्तते इत्यर्थः। अस्मिन् वाक्ये अज्ञानस्य आश्रयः कः? कस्य अज्ञानं? मम अज्ञानम् इत्युक्ते अज्ञानस्य आश्रयः अहम्। अज्ञानस्य विषयः कः? घटः। यदि घटं न जानामि तर्हि अज्ञानस्य विषयः घटो भवति। एवं सर्वस्यापि अज्ञानस्य आश्रयः विषयश्च वक्तव्यो भवति। एवमेव यद् मूलाज्ञानं वर्तते तस्यापि आश्रयः कः, विषयः कः इति वक्तव्यं भवति। संक्षेपशारीरकाणां मते, संक्षेपशारीरककाराणां मते तु शुद्धचैतन्यम् एव अज्ञानस्य आश्रयोऽपि भवति, विषयोऽपि भवति। आश्रयत्वविषयत्वभागिनी निर्विभागचितिरेव केवला इति संक्षेपशारीरककाराणां वचनम्। आश्रयत्वविषयत्वभागिनी
निर्विभागचितिरेव केवला इति। किन्तु वाचस्पतिमिश्राणां मते अज्ञानं जीवाश्रितम् इत्युच्यते। तस्मात् तेषां मते जीवः कः इत्युक्ते अज्ञानस्य आश्रयभूतं चैतन्यम्, जीवचैतन्यं, जीवः इति। तर्हि ईश्वरः कः? अज्ञानस्य विषयः। अज्ञानस्य विषयभूतं यच्चैतन्यं वर्तते सः ईश्वरः इति। अज्ञानविषयीकृतं चैतन्यम् ईश्वरः नाम अज्ञानविषयत्वावच्छिन्नं चैतन्यम् ईश्वरो भवति, ईश्वरः इत्युच्यते। अज्ञानाश्रयीभूतं च जीवः, अज्ञानाश्रयीभूतं चैतन्यं जीवः इति वाचस्पतिमिश्राः। एवं वाचस्पतिमिश्राः जीवेश्वरभेदं व्यवस्थापयन्ति। वस्तुगत्या तु एकमेव चैतन्यं, किन्तु तदेव चैतन्यं यदा अज्ञानस्य आश्रयो भवति तदा तच्चैतन्यं जीवः इत्युच्यते। यदा चैतन्यम् अज्ञानस्य विषयो भवति तदा ईश्वरः इत्युच्यते इति तेषां प्रक्रिया। अस्मिंश्च पक्षे अज्ञाननानात्वाज्जीवनानात्वम्, अस्मिन् पक्षे जीवनानात्वं कथमुपपाद्यते इति चेत् अज्ञानस्य नानात्वं स्वीक्रियते। एकमेव अज्ञानं नास्ति, अज्ञानं नाना नाम बहूनि अज्ञानानि सन्ति। यावन्तो जीवाः सन्ति तावन्ति अज्ञानानि सन्ति इत्येतेषां पक्षः। नाम मम अज्ञानमेकं, भवतः अज्ञानमेकम्, अस्य अज्ञानमेकम्, अस्याः अज्ञानमेकम्, एवम् अज्ञान नानात्वं स्वीक्रियते। तस्मात् जीवनानात्वं, यावन्ति अज्ञानानि सन्ति तावन्तो जीवाः सन्ति। नाम एकैकस्य अज्ञानस्य आश्रयभूतं चैतन्यम् एकैको जीवो भवति इति जीवनानात्वम् उपपाद्यते। प्रतिजीवञ्च प्रपञ्चभेदः, अयम् अस्याः प्रक्रियायाः अपरो विशेषः। प्रायः वयम् एकः एव प्रपञ्चः अस्ति इति वदामः, किन्तु वाचस्पतिमिश्राः वदन्ति प्रतिजीवञ्च प्रपञ्चभेदः। तत्र प्रपञ्चस्य कारणं किम्? अज्ञानम्। नाम एकैकम् अपि अज्ञानम् एकैकं प्रपञ्चं सृजति। एवम् एकैकस्मादज्ञानात् एकैकः प्रपञ्चः सृष्टो भवति इति प्रपञ्चनानात्वं वर्तते, प्रपञ्चभेदो वर्तते। मम अज्ञानेन सृष्टः प्रपञ्चः अन्यः, भवतः अज्ञानात् सृष्टः प्रपञ्चः अन्यः इति यावन्ति अज्ञानानि तावन्तो प्रपञ्चाः अपि सन्ति इत्येषां मतम्। प्रतिजीवञ्च प्रपञ्चभेदः, मम प्रपञ्चः अन्यः, भवतः प्रपञ्चः अन्यः इति
प्रपञ्चभेदः अप्यस्ति। जीवस्य एव स्वाज्ञानोपहिततया जगदुपादानत्वम् अस्मिन् पक्षे जगतः उपादानकारणं कः? प्रायः अन्ये सर्वेपि ईश्वरं प्रपञ्चस्य उपादानकारणं मन्वते, किन्तु वाचस्पतिमिश्राणां मते वस्तुगत्या जीवः एव प्रपञ्चस्य उपादानकारणम्। कुतः? यः अज्ञानस्य आश्रयो भवति सः एव, नाम अज्ञानस्य आश्रयभूतं चैतन्यमेव प्रपञ्चस्य उपादानं भवेत्। नाम अज्ञानं स्वस्य आश्रये एव प्रपञ्चं सृजति। एवं जीवस्यैव स्वाज्ञानोपहिततया जगदुपादानत्वं, जीवः एव स्वस्य स्वाज्ञानोपहितो भवति, नाम स्वस्य अज्ञानेन उपहितो भवति। तस्मात् जीवः एव प्रपञ्चस्य उपादानं भवति, नाम मम प्रपञ्चस्य अहमेव उपादानम्। ननु अविद्या यदि, अत्र व्याख्यानं पठामि, ननु अविद्या यदि जीवाश्रिता तदा ब्रह्म कथं प्रपञ्चोपादानं परिणममाना विद्याश्रयत्वाभावात्। अत्र वेदान्ते किमुच्यते इति चेत् अज्ञानं जगतः परिणाम्युपादानं भवति। यथा अस्माभिः पूर्वं पठितो वर्तते, माया जगतः परिणाम्युपादानम्, नाम माया परिणामं प्राप्य जगत् सृजति। यदा माया परिणाम्युपादानं भवति तदा मायायाः अधिष्ठानभूतं ब्रह्म जगतः विवर्तोपादानम् इत्युच्यते। नाम यः मायायाः आश्रयः स एव जगतः विवर्तोपादानं भवेत् इति इयं प्रक्रिया। किन्तु अस्मिन् पक्षे, वाचस्पतिमिश्राणां पक्षे, ब्रह्मणः अज्ञानाश्रयत्वं नास्ति। यदि ब्रह्म अज्ञानस्य आश्रयो न भवति तर्हि ब्रह्मणः जगदुपादानत्वं वक्तुं न शक्यते। नाम जगतः विवर्तोपादानं ब्रह्म इति वक्तुं न शक्यते। कुतः? तस्य अज्ञानाधिष्ठानत्वं नास्ति, अज्ञानाश्रयत्वं नास्ति। यः अज्ञानस्य आश्रयो भवति तस्यैव जगतः विवर्तोपादानत्वं शक्यते। इत्याशङ्क्य अनावृतत्वेन जडशक्त्ययोगात् न ब्रह्मणः उपादानत्वम्। अत्र एवं समाधीयते, वाचस्पतिमिश्राणां पक्षे ब्रह्मणः जगदुपादानत्वं नास्ति, ब्रह्म जगदुपादानं न भवति, जगतः विवर्तोपादानं ब्रह्म इति नाङ्गीक्रियते। किन्तु पुरत्रये क्रीडति यश्च जीवः ततस्तु जातं सकलं विचित्रम् इति श्रुतेः जीवस्यैव उपादानत्वं स्वीक्रियते। नाम जीवचैतन्यम् एव जगतः विवर्तोपादानं भवति।
इति येषां मतम्। जीवस्यैव स्वाज्ञानोपहिततया जगदुपादानत्वात्। स्वाज्ञानोपहिततया नाम स्व अज्ञानाश्रयत्वात् इत्यर्थः। जीवः एव अज्ञानस्य आश्रयः, तस्मात् जीवस्यैव जगदुपादानत्वम्। यदि अत्र स्थापयामः, ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।